Today I am going to tell you shloka for requesting forgiveness for one's offense. Mantrahinam kriyahinam bhaktihinam janardana yat pujitam maya deva paripurnam tad astu me. यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत् सर्वं क्षन्तुम् अर्हसि। अपराध सहस्राणि क्रियन्ते हर्निशं मायादासो हम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मायादेवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराध सहस्राणि क्रियन्ते हर्निशं माया दासो हम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मायादेवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराध सहस्राणि क्रियन्ते हर्निशं माया दासो हम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मायादेवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराध सहस्राणि क्रियन्ते हर्निशं माया दासो हम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मायादेवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराध सहस्राणि क्रियन्ते। अहर्निशं मायादासोऽहम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं माया देवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराधसहस्राणि क्रियन्ते हर्निशं माया दासोऽहम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं माया देवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराधसहस्राणि क्रियन्ते हर्निशं माया दासोऽहम् इतीमं मत्वा क्षमस्व मधुसूदना। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं माया देवा परिपूर्णं तदस्तु मे। यदत्तं भक्तिमन्त्रेण पत्रं पुष्पं फलं जलम् अवेदितं नैवेद्यं तु तद् गृहाननुकम्पया। विधिहीनं मन्त्रहीनं यत्किंषड् उपापदितं किर्यमन्त्रविहीनं वतत्सर्वं क्षन्तुम् अर्हसि। अपराधसहस्राणि क्रियन्ते हर्निशं माया दासोऽहम् इतीमं मत्वा क्षमस्व मधुसूदना।